कृतविदुषबलैकृतवासुकिः भवो भवतु भव्याय लीलाताण्डवपण्डितः निजनिर्मितकारिकावलीवनिसंक्षिप्तचिरन्तनोक्तिभिः विशदीकरवाणि कौतुकान्नराजीवदयावशंवदः नूतनजलधररुचये गोपवधूटीनुकूलचौराय तस्मै कृष्णाय नमः संसारमहीरुहस्य बीजाय। सिद्धान्तमुक्तावल्याम् अष्टम नवम कारिके तत्र सामान्यं द्विविधं प्रोक्तम् इति सामान्यस्य प्रकारः जातेः प्रकारः उच्यते। पराजातिः अपराजातिः इति द्रव्यादित्रिषु विद्यमानाया जातिः वर्तते। सा जातिः सर्वथा पराजातिः सत्ता इत्युच्यते। द्रव्यत्वं द्रव्यमात्रवृत्ति, गुणत्वं गुणमात्रवृत्ति, एवं पृथिवीत्वं पृथिवीमात्रवृत्ति, एवं घटत्वं घटमात्रवृत्ति, आपेक्षिकत्वम् इदं परत्वम् अपरत्वम् उभयमपि। द्रव्यत्वापेक्षया सत्ता पराजातिः। अतः द्रव्यगुणे त्रिषु वर्तते। परा नाम अधिकदेशवृत्तिः जातिः पराजातिः। अग्रे अत्रैव उच्यते पराजातिः नाम अधिकदेशवृत्तिः। द्रव्ये गुणे कर्मणि इति त्रिषु वर्तते। अतः सर्वथा पराजातिः इति चेत् सत्ताजातिः। द्रव्यत्वं द्रव्ये अस्ति। पृथिवीत्वापेक्षया द्रव्यत्वं नवद्रव्येषु वर्तते। नवद्रव्येषु वर्तते। एवं घटत्वं घटमात्रे वर्तते। अतः घटत्वापेक्षया पृथिवीत्वं पराजातिः, द्रव्यत्वापेक्षया पृथिवीत्वम् अपराजातिः, जलत्वमपि अपराजातिः। अतः पृथिवीत्वं पराजातिः अपि भवति अपराजातिः अपि भवति। घटत्वापेक्षया पराजातिः, घटत्वं तु घटमात्रे अस्ति। पृथिवीत्वं तु घटेपि अस्ति, कुड्येपि अस्ति, कुसूलेपि अस्ति, वस्त्रेपि वर्तते, सर्वत्रापि अस्ति। पार्थिव पृथिवीपदार्थेषु सर्वत्रापि वर्तते पृथिवीत्वं। घटत्वं घटमात्रे अस्ति। अतः पृथिवीत्वापेक्षया घटत्वम् अल्पदेशवृत्ति, अतः अपरा। पृथिवीत्वं घटत्वापेक्षया अधिकदेशवृत्ति, अतः परा। सत्तापेक्षया तु अल्पदेशवृत्तिः, अतः अपरा। अतः पृथिवीत्वं पराजातिः अपि भवति अपराजातिः अपि भवति। द्रव्यत्वापेक्षया अपराजातिः, घटत्वापेक्षया पराजातिः। अतः जातिः या वर्तते तत्र परत्वम् अपरत्वम् उभयमपि अपेक्षया भवति। किमपेक्षया परं किमपेक्षया अपरम् इति। यथा एकस्य पितुः त्रयः पुत्राः, तर्हि अत्र ज्येष्ठः कः इति प्रश्ने सर्वज्येष्ठस्तु ज्येष्ठ एव। द्वयोर्मध्ये वक्तव्यं चेत् तदानीं मध्यमः ज्येष्ठः, परन्तु कनिष्ठः तु सर्वथा कनिष्ठः। मध्यमः यो वर्तते सः ज्येष्ठोऽपि भवति कनिष्ठोऽपि भवति। तृतीयापेक्षया मध्यमः ज्येष्ठः, तृतीयापेक्षया प्रथमापेक्षया तु मध्यमः कनिष्ठः। अतः मध्यमे कनिष्ठत्वं ज्येष्ठत्वम् उभयमपि अस्ति। एवं पृथिवीत्वं परापि जातिर्भवति अपरापि जातिर्भवति। द्रव्यत्वापेक्षया अपराजातिः, एवञ्च घटत्वापेक्षया पराजातिः। एवं सर्वत्रापि आपेक्षिकम् इदम् इति कृत्वा तत्र तत्र परत्वम् अपरत्वम् अस्माभिः अनुसन्धेयम्। एषा जातिः नित्यम् एकम् अनेकानुगतम् इत्येवं रूपेण प्रोक्तम्।
नित्यत्वे सति अनेकसमवेतत्वम्। एषा जातिः नित्या त्रिषु कालेषु वर्तते। नाम द्रव्योत्पत्तेः पूर्वमपि आसीत्, इदानीमपि वर्तते, अग्रेपि भविष्यति। त्रैकालिकसंसर्गः यस्य वर्तते सः नित्यः। यस्य उत्पत्तिः नास्ति, नाशोऽपि नास्ति, सः नित्यः। घटत्वं नित्यं, घटः नित्यः। वस्त्रत्वं नित्यं, वस्त्रः वस्त्रम् अनित्यं। पटः अनित्यः, पटत्वं तु नित्यम्। अत एव एतत् पटोत्पत्तेः पूर्वं यत् पटमासीत् तत्रापि पटत्वं वर्तते, आसीदेव, वर्तते एव। तदेव पटत्वम् इदानीम् अत्र आलोक्यते। अतः पटत्वम् एकमेव, भिन्नं भिन्नं नास्ति। पटः भिन्नः, सः प्राचीनो पटः, एषः नवीनो पटः, अन्यः भविष्यत्पटः। त्रिष्वपि पटत्वं तु समानरूपेण नित्यमेव भवति। यद् तत् पटत्वमस्ति, अतः भविष्यत्पटे अपि पटप्रतीतिः भवति। किमाधारेण? पटत्वाधारेण। अन्यथा नूतनपटः आयाति चेत् तत्र पटत्वग्रहण अभावात् अयं पटः इत्येव वक्तुं न शक्यते। मनुष्यत्वस्य आलोकनं भवति, दर्शनं भवति, अतः मनुष्यः इत्युच्यते। अन्यथा मृगः इति कथयति, न एवं कथयति। मृगत्वं नालोकितं, मृगोऽपि सः, परन्तु मृगत्वं नालोकितं, मनुष्यत्वम् आलोकितं। मनुष्यत्व असाधारणधर्मः मया साक्षात्कृतः, अतः अयं मनुष्यः इत्युच्यते मया। पुस्तकत्वं ज्ञातं, तदाधारेणैव सर्वमालोक्य पुस्तकं पुस्तकम् इत्येवं रूपेणैव वदामः। भिन्न भिन्न आकारेण, भिन्न भिन्न विषयावलम्बित्वेन, भिन्न भिन्न स्वरूपेण, भिन्न भिन्न वर्णैः, भिन्न भिन्न परिमाणैः अपि पुस्तकानि भवन्ति। सर्वत्रापि पुस्तकम् इत्येव व्यवहारः। कथं? सर्वत्रापि पुस्तकत्वं दृष्टं, तत् पुस्तकत्वस्य आधारेण इदं पुस्तकम् इत्येवं रूपेण प्रतीतिः भवति। घटत्वस्य आधारेण अयं घटः इति प्रतीतिः भवति। अतः तत्र ज्ञानमेव तदाधारेण भवति। तर्हि सा जातिः नित्या। सर्वाः अपि जातिः न भवति। यस्य जातिलक्षणम् अन्वितं भवति सा एव जातिः, तदेव सामान्यम्। अन्यत् सर्वम् उपाधिः। यथा आकाशत्वं जातिः न, उपाधिः। अखण्ड आकाशे विद्यमानः एकः धर्मः आकाशत्वं, सः जातिः न। किमर्थम्? आकाशम् एकमेव, नानाव्यक्तिवृत्तिः एव खलु जातिर्भवति। नैकेषु घटेषु विद्यमानं घटत्वमेव जातिः भवति। एकव्यक्तिवृत्तिः जातिः न भवति। अतः अनेकम् इत्युक्तं, नित्यम् एकम् अनेकेषु विद्यमानं। केन सम्बन्धेन? समवायसम्बन्धेन। अतः समवेतम् इत्युक्तं। पूर्वमेव दृष्टं खलु अस्माभिः। द्रव्यं द्रव्ये गुणः समवायसम्बन्धेन भवति, समवेतः भवति। एवं द्रव्यं द्रव्ये कर्म अपि समवेतं भवति, नाम समवायसम्बन्धेन भवति। एवं द्रव्ये गुणे च कर्मणि च जातिः नाम सामान्यं केन सम्बन्धेन भवति? समवायसम्बन्धेन भवति। समवेतः समवायसम्बन्धेन भवति इति चेत् नित्यसम्बन्धः सः, नाम नित्यं वर्तते इत्यर्थः। यावता पटः उत्पन्नः तावता आरभ्य पटनाशपर्यन्तमपि पटत्वं पटे एव भवति। समवेतः समवायसम्बन्धेन विद्यमानः। पटः नष्टो भवति परन्तु पटत्वं नष्टं न भवति। पटत्वं नष्टं भवति चेत् अन्यपटदर्शनेन पटबुद्धिः न भवेत्।
अतो हि पटत्वं नष्टं तत्र विद्यमानं पटत्वम् अन्यत् अत्र विद्यमानं पटत्वम् अन्यत् इत्येवं रूपेण स्यात् पटत्वम् अन्यन्न तत्र विद्यमानपटस्य वर्णः अन्यः अत्र विद्यमानपटस्य वर्णः अन्यः तत्र विद्यमानपटस्य अवयवाः तन्तवः भिन्नाः अत्र विद्यमानपटस्य अवयवाः तन्तवः भिन्नाः तत्र विद्यमानपटस्य कालः भिन्नः उत्पत्तिकालः अस्य कालः भिन्नः एवं भवेत् परन्तु पटगतं पटत्वं तु भिन्नं नास्ति पटगतं पटत्वं भिन्नं न अत एव एतत् पटदर्शनेपि पट इति बुद्धिः भवति तत्पटदर्शनेपि पट इति बुद्धिः भवति एतत् पटनाशानन्तरं तत्पटदर्शनेपि पट इति बुद्धिः भवति अतः पटत्वं न नष्टं भवति अतः जातिः नित्यः अत एव उक्तं नित्यम् इति किं सामान्यं नित्यं सामान्यम् एकं सामान्यम् अनेकसमवेतम् अनेकेषु समवायसम्बन्धेन वृत्ति किं तत् सामान्यम् केवलं नित्यम् इति वदामः चेत् आकाशेपि नित्यत्वमस्ति एकम् इति वदामः चेत् एकत्वम् आकाशेपि अस्ति अनेकसमवेतम् इति वदामः चेत् अनेकेषु समवायसम्बन्धेन गुणः अपि अस्ति अनेकेषु घटेषु रूपं समवायसम्बन्धेन वर्तते अतः एतद् दलत्रयं सहितमेव लक्षणम् अनेकेषु वृत्तिः इत्यपि न अनेकसमवेतम् इत्येवं रूपेण लक्षणं तद्दलप्रयोजनादिकं ह्यः अस्माभिः आलोकितम् अनेकवृत्तिः संयोगोऽपि भवति करयोः संयोगः हस्तयोः संयोगः संयोगः कयोः अनयोः संयोगः कुत्र अस्ति अनयोर्वर्तते अत्रापि अस्ति अत्रापि अस्ति एकस्मिन् नास्ति अतः एषः संयोगः गुणः केन सम्बन्धेन वर्तते अत्र समवायसम्बन्धेन संयोगः गुणगुणिनोः समवायः सम्बन्धः एवम् अत्रापि संयोगः अस्ति केन सम्बन्धेन वर्तते समवायसम्बन्धेन वर्तते अनेकेषु समवायसम्बन्धेन वृत्तित्वं संयोगस्य अस्ति अनेकसमवेतत्वम् आगतं परन्तु संयोगः नित्यः नास्ति अतः नित्यत्वम् इति उक्तं संयोगः अनेकसमवेतः परन्तु संयोगः अनित्यः नित्यः नास्ति अतः नित्यत्वे सति अनेकसमवेतत्वं जातेः लक्षणं सामान्यस्य लक्षणम् इति स्पष्टरूपेण तत्र मुक्तावल्याम् उपपादितं पश्यन्तु पङ्क्तिः एकवारं पठामः आलोकितं तत् तथापि अनेकसमवेतत्वं संयोगादीनामप्यस्ति इत्यदुक्तं नित्यत्वे सति इति अस्तु नित्यत्वे सति समवेतत्वम् इति वदामः चेत् तद् गगनपरिमाणे अपि अस्ति गगनपरिमाणं नाम विभुपरिमाणं विभुपरिमाणं गगने अस्ति तत्परिमाणं केन सम्बन्धेन वर्तते समवायेन अस्ति अनेक नित्यत्वे सति समवेतत्वं समवायसम्बन्धेन वर्तित्वमस्ति परन्तु अनेकसमवेतत्वं नास्ति गगनपरिमाणे एकसमवेतमेव गगनमेकम् अतः तत्र गगने विभुपरिमाणं समवायसम्बन्धेन एकस्मिन्नेव वर्तते एकसमवेतत्वमस्ति अनेकसमवेतत्वं नास्ति इति कृत्वा तत्र अतिव्याप्तिः न भवति अतः उक्तम् अनेकेति नित्यत्वे सति एकवृत्तित्वं नित्यत्वे सति अनेकवृत्तित्वम् अत्यन्ताभावस्यापि वर्तते अत्यन्ताभावः नित्यः अत्यन्ताभावः पूर्वकालेपि अस्ति अस्मिन् कालेपि अस्ति भविष्यत्कालेपि अस्ति कालः द्रव्यं काले द्रव्ये अभावः वर्तते केन सम्बन्धेन वर्तते कालिकसम्बन्धेन वर्तते अथवा स्वरूपसम्बन्धेन वर्तते इति वक्तव्यं काले अभावः सम्बन्धेन वर्तते कालिकसम्बन्धेन वर्तते अथवा स्वरूपसम्बन्धेन वर्तते अत्र किमस्ति नित्यत्वे सति नित्यत्वे सति अनेकवृत्तित्वं नित्यत्वे सति अनेकवृत्तित्वम् अनेकेषु कालेषु नित्यस्य अत्यन्ताभावस्य वृत्तित्वमस्ति कालिकसम्बन्धेन काले वर्तते पूर्वकालेपि आसीत् अस्मिन् कालेपि वर्तते भविष्यत्कालेपि भविष्यति अतः किमुक्तम् अनेकसमवेतत्वम् इत्युक्तम्
अनेकेषु कालेषु अत्यन्ताभावः कालिकसम्बन्धेन वर्तते अथवा स्वरूपसम्बन्धेन अनेकेषु स्थानेषु अपि भवति, परन्तु समवायसम्बन्धेन न वर्तते। अतः समवेतत्वम् इत्युक्तं नित्यत्वे सति अनेकवृत्तित्वं नास्ति, अपि तु अनेकसमवेतत्वम्। अनेकसमवेतत्वं जातु वर्तते, एवञ्च अनेकसमवेतत्वम् अत्यन्ताभावे नास्ति इति तत्र न अतिव्याप्तिः। अतः वृत्तित्वसामान्यं विहाय किमुक्तं? समवेतत्वम् इत्युक्तं। नित्यत्वे सति अनेकवृत्तित्वं न, अपि तु नित्यत्वे सति समवेतत्वमेव सामान्यस्य लक्षणम्। अनेक इत्युक्तं खलु, नित्यत्वे सति एकवृत्तिः भवतु विद्यत्, एकव्यक्तिवृत्तिः, जातिरेव न भवति, तदेव उक्तम्। आकाशत्वं न जातिः, एकस्मिन्नेव वर्तते, अतः बहुषु भवति चेदेव सा जातिः। अतः वदति एकव्यक्तिमात्रवृत्तिस्तु न जातिः। अतः एकां कारिकां दर्शयित्वा तत्र जातेः बाधकाः ये वर्तन्ते तत्सङ्ग्रहं करोति। जातिबाधकसङ्ग्रहः इति षड्जातिबाधकसङ्ग्रहः। एतादृशजातिबाधकरहित नित्यत्वे सति अनेकसमवेतः यः भवति तत्तादृशः एव सामान्यरूपेण अवतिष्ठते, जातिरूपेण भवति। अतः नित्यत्वे सति अनेकवृत्तित्वम् इति तावदेव न, जातिबाधकरहित नित्यत्वे सति नित्यः अनेकसमवेतः यो वर्तते स एव जातिविशेषः इत्युच्यते। अतः ते षड्बाधकाः के इति चेत् तद्भक्ति। व्यक्तेरभेदस्तुल्यत्वं संकरोथानवस्थितिः रूपान्यसम्बन्धो जातिबाधकसङ्ग्रहः। एतस्य श्लोकस्यापि कण्ठस्थीकरणं कर्तव्यम्। व्यक्तेरभेदः तुल्यत्वं संकरः अनवस्थितिः रूपहानिः एवञ्च असम्बन्धः सम्बन्धाभावः इति षट् जातिबाधकाः। नित्यत्वे सति अनेकसमवेतः एवञ्च एतादृशबाधकरहितः एव धर्मः जातिः भवति। एकैकमपि निरूपयति स्वयमेव। तत् कथमिति आलोकयामः अत्रैव। अत्रैव अस्ति खलु। तत्र एकव्यक्तिवृत्तिस्तु जातिः न इत्युक्तं खलु। अतः तदेव वदति अत्र व्यक्तेरभेदः तुल्यत्वं संकरः अथ अनवस्थितिः। व्यक्तिः एकः भवति चेत् तुल्यव्यक्तिवृत्तिभेदश्च जातिः न भवति। अत्र पास् करोतु। व्यक्तिः एकः भवति चेत् तदानीं तत्र विद्यमानः धर्मः जातिः न भवति। तदेव आकाशत्वं न जातिः। एकव्यक्तिः, व्यक्तिः अभिन्नः एक एव। घटाकाशः अन्यः मठाकाशः अन्यः इति न। कुतः? घटाकाशः मठाकाशः तस्य भित्तिः अस्ति खलु, तदाधारेण अभूत्। तन्निष्कासने पुनः उभयम् एकमेव। अतः उपाधि आधारेण भवति तत्। अतः आकाशम् इत्याकारकं तु एकमेव। एकव्यक्तिवृत्तिः जातिः न भवति। एकव्यक्तिवृत्तेः जातिरूपेण स्वीकारे बाधकः इत्यर्थः। अतः आकाशत्वादेः जातित्वे बाधकम्। एवं
दिक्त्वं दिगपि एका एव प्राची अवाची इत्यादि रूपेण तत् केवलम् औपाधिकः भेदः अतः दिक्त्वमपि जातिः न भवति अतः आकाशत्वादेः जातेः जातित्वे व्यक्तेरभेदः बाधकं भवति एवं तुल्यत्वं न जातिः नाम तुल्यव्यक्तिवृत्तित्वं जातिः न भवति एक समानव्यक्तिवृत्तित्वम् अर्थः इत्यर्थः समानव्यक्तौ इदानीं घटः अस्ति घटे घटत्वं कलशत्वम् उभयमपि अस्ति तो कलशत्वं घटत्वम् उभयं तुल्यमेव समानमेव एकस्मिन्नेव व्यक्तौ विद्यमानं यद् अतः तद्व्यक्ति समानरूपेण वर्तते इति कृत्वा कलशत्वे घटत्वं बाधकं भवति घटत्वे कलशत्वं बाधकं भवति अतः एकव्यक्तिवृत्तिः यथा जातिः न भवति तथा तुल्यः समानः अपि जातिः न भवति तयोर्मध्ये एकः एव जातिः भवति इत्यर्थः घटत्वकलशत्वादीनां जातीनां भेदे तत् बाधकं कलशत्वमपि जातिः घटत्वमपि जातिः भवति इति न मनुष्यः अस्ति मनुष्ये मनुष्यत्वं नरत्वम् उभयमपि जातिः इति न भवति यदा मनुष्यत्वं जातिः भवति अथवा नरत्वं जातिः भवति उभयं तुल्यव्यक्तिवृत्तिः अतः तुल्यव्यक्तिवृत्त्योः जातित्वे बाधकम् इत्यर्थः एवं संकरः सांकर्यं जातिः जातित्वे बाधकं सांकर्यं नाम किं चेत् तद्भक्ति तत्र दिनकर्यां संकरः इत्यस्य व्याख्यानं वर्तते पूर्वं भवत्कृते तत्र न्यायबोधिनी पठनवेलायामपि संकरस्य स्वरूपमागतं किं नाम संकरः परस्पर अत्यन्ताभाव समानाधिकरणयोः धर्मयोः एकत्र समावेशः अत्यन्ताभाव समानाधिकरणयोः धर्मयोः एकत्र समावेशः तत् कथं तत्र भूतत्वमूर्तत्वयोः जातित्वे बाधकम् इत्येवं रूपेण वदन्ति भूतत्वादेः जातित्वे बाधकं भूतानि कानि पंच कानि तानि पृथिव्यप्तेजो वायु आकाशरूपाणि आकाशरूपाणि तान्येव खलु भूतानि नाम भूतत्वं तत्र अस्ति भूतत्वं नाम बहिरिन्द्रियप्रत्यक्षयोग्यत्वं बाह्यैः इन्द्रियैः यत् प्रत्यक्षयोग्यं भवति तद्भूतम् पृथिव्यादिकं तु बाह्येन्द्रियैः एव खलु गोचरी भवन्ति पृथिवी घ्राणेन जलं रसनया पृथिव्यां तेजः चक्षुषा वायुः त्वचा आकाशं तो श्रोत्रेण है ना शब्दगुणगत्वात् आकाशस्य श्रोत्रेण एवं रूपेण पंच अपि भूतानि पंचेन्द्रियगोचराणि बाह्येन्द्रियगोचराणि अतः उक्तं बाह्येन्द्रियगोचरत्वं भूतत्वं बाह्येन्द्रिय बाह्यप्रत्यक्षयोग्यत्वम् इत्युक्तम् आत्मा भूतं न भवति कुतः आत्मा मनोरूपेण इन्द्रियेण स्वात्मा ग्राह्यो भवति अन्तरिन्द्रियग्राह्यत्वं तत् अत्र बहिरिन्द्रियग्राह्यत्वम् इत्युक्तत्वात् बहिरिन्द्रियप्रत्यक्षविषयत्वं भूतत्वं मूर्तानि कानि तदपि आगतं खलु मूर्तानि कानि मूर्तं नाम क्रियावत्वं क्रियावन्तीनि मूर्तानि तानि कानि जलं तेजः वायुः मनः आकाशं न भवति कुतः आकाशं मूर्तद्रव्यं न क्रिया नास्ति एकमेव खलु सर्वत्र विभु कालोऽपि न विभु
दिगपि न आत्मापि विभुः अवशिष्टं मनः मनः तु प्रत्येकम् आत्मनः कृते एकैकं मनः मनः वेगेन इतः अन्यत्र गच्छति अत एव मनोवेगः इत्येवं रूपेण व्यवहारः अतः मनसः गतिः अस्ति गतेः सत्त्वात् मनः क्रियावत्त्वं तत्रापि अस्ति अतः क्रियावन्तीनि मूर्तानि क्रियावत्त्वं मूर्तत्वस्य लक्षणम् अत्र पश्यन्तु भूतत्वं पृथिव्यादि पंचसु एवं मूर्तत्वं पृथिव्यादि चतुर्षु मनसि च भूतत्वमपि पंचसु वर्तते मूर्तत्वमपि पंचसु वर्तते परन्तु मूर्तत्वं आकाशे अधिकरूपेण वर्तते भूतत्वम् आकाशे अधिकरूपेण वर्तते मूर्तत्वं मनसि अधिकरूपेण वर्तते भूतत्वमूर्तत्वे उभे कुत्र स्तः पृथिव्यप्तेजो वायुषु सत्यं खलु पृथिव्यामपि जलेपि तेजसि अपि वायावपि भूतत्वमपि अस्ति मूर्तत्वमपि अस्ति उभयम् एकत्र भवति चेत् किम् अहमपि अस्मिन् प्रकोष्ठे अस्मि भवान् अपि अस्मिन् प्रकोष्ठे अस्ति तर्हि आवाम् एकप्रकोष्ठनिष्ठौ आवयोः अधिकरणं समानम् आवयोः अधिकरणं समानम् अतः आवां समानाधिकरणौ सत्यं खलु एवं लेखिनी अपि एतस्मिन् पुस्तके अस्ति उपनेत्रमपि एतस्मिन् पुस्तके अस्ति अतः नेत्र उपनेत्र लेखिन्यौ समानाधिकरणौ एकाधिकरणवर्तिनौ अत्र समानाधिकरणाः के मूर्तत्व भूतत्वे कुत्र अधिकरणे कस्मिन् अधिकरणे पृथिव्यप्तेजो वायुषु पृथिव्यप्तेजो वायुषु भूतत्वमपि अस्ति मूर्तत्वमपि वर्तते अतः भूतत्वमूर्तत्वे समानाधिकरणे पृथिव्यादि चतुष्टय अंतर्भावेण समानाधिकरणे एकत्र वर्तते परन्तु इमौ द्वावपि अन्यत्र एकत्र समान अधिकरणे न भवतः कुत्र आकाशे एवञ्च मनसि मनसि किमस्ति मूर्तत्वम् आकाशे किमस्ति एवञ्च भूतत्वं विहाय मूर्तत्वं मनसि भवति मूर्तत्वं विहाय भूतत्वम् आकाशे वर्तते भूतत्वं विहाय मूर्तत्वं मनसि मूर्तत्वं विहाय भूतत्वम् आकाशे अतः इमौ द्वावपि आकाशमनसोः अन्तर्भावेण समानाधिकरणौ न भवतः परस्परम् इमौ द्वौ कौ द्वौ भूतत्वमूर्तत्वे इमे द्वे भूतत्वमूर्तत्वे आकाशमनसोः समानाधिकरणौ न भवतः परस्पर असमानाधिकरणयोः तयोः अत्र एकत्र समावेशः कुत्र पृथिव्यादिचतुष्टये पृथिव्यां जले तेजसि वायौ च भूतत्वमूर्तत्वे समानाधिकरणौ भवतः इदानीं पश्यन्तु परस्पर असमानाधिकरणयोः एकत्र समावेशः भवति चेत् संकरः लोकेपि एतदेव आतो संकर छे इति वदन्ति खलु
अयं शङ्करजातौ समुत्पन्नः इति वदन्ति। एकः हिन्दूबान्धवः अपरः मुस्लिं बान्धवः, तयोः सम्बन्धो जातः। हिन्दूबान्धवः मुस्लिं महिला, तयोः सम्बन्धेन समुत्पन्नः पुत्रः न हिन्दू न मुस्लिं, शङ्करः। हिन्दौ मुस्लिं न भवति, मुस्लिं मध्ये हिन्दू न भवति, परस्पर असमानाधिकरणयोः तयोः एकत्र समावेशः, अतः सः शङ्करः। जातिभ्रष्टादीनां विषये एवमेव उच्यते। ब्राह्मणः क्षत्रियस्त्री, तयोः समुत्पन्नः पुत्रः न ब्राह्मणः न क्षत्रियः अपि तु शङ्करः, है ना? तदेव उक्तं श्रीकृष्णेन शङ्करो नरकायैव कुलघ्नानां कुलस्य च। साङ्कर्यं किं भवति? कुलं हन्ति। कं कुलं हन्ति? हिन्दूकुलमपि हन्ति, मुस्लिं कुलमपि हन्ति, ब्राह्मणकुलमपि हन्ति, एवं क्षत्रियकुलमपि हन्ति। अतः कुलहननकार्यं तत् साङ्कर्यं। कुलहननं भवति चेत् किं? नरकमेव। नरके नियतं वासः। ये स्वकुलस्यैव हननं कुर्वन्ति, स्वकुलस्य, स्वमातुः, स्वबन्धुः, स्वपितृः, पितृव्यः, स्वपितरः, स्वपितामहः, एतेषां हननं करोति चेत् स्वकुलहननं खलु। अतः नरकं तत्र पापस्य फलम्। अतः शङ्करः जातेः बाधकः। सः का जातिः इति चेत् न कापि जातिः इत्येव उच्यते। अतः जातित्वे बाधकं साङ्कर्यम्। तत्रापि मनुष्यत्वमस्ति, अत्रापि मनुष्यत्वमस्ति। मनुष्यत्वं नास्ति इति न वदामः। हिन्दूबान्धवे अपि मनुष्यत्वमस्ति, मुस्लिं बान्धवे अपि मनुष्यत्वमस्ति, उभावपि मनुष्यौ एव। परन्तु न हिन्दुः न मुस्लिं न म्लेच्छः न हिन्दू। अतः मतान्तरस्थः सः भवति। अत्रापि समावेशो न भवति, तत्रापि न समावेशो न भवति। अतः साङ्कर्यं दोषः। एवमत्रापि भूतत्वमूर्तत्वे परस्पर असमानाधिकरणौ तयोः एकत्र समावेशः अभूत् पृथिव्यादिचतुष्टये। अतः भूतत्वमपि न जातिः न जातिः, मूर्तत्वमपि न जातिः। भूतत्वमूर्तत्वे न जातिरूपे भवतः एकत्र समावेशात् भूतत्वमूर्तत्वयोः। भूतत्वम् एकं नित्यम् अनेकसमवेतमपि, मूर्तत्वमपि नित्यम् एकम् अनेकसमवेतमपि, परन्तु साङ्कर्यरूपस्य जातिबाधकस्य तत्र सत्त्वात् जातिः न भवति। ब्राह्मणत्वं जातिः ब्राह्मणेषु वर्तते, क्षत्रियत्वं जातिः क्षत्रियेषु वर्तते। तयोः एकत्र समावेशात् तत्र ब्राह्मणत्वं क्षत्रियत्वम् उभयमपि नास्ति। अतः शङ्करत्वं जातिर्न भवति। इसलिए उसको कहीं भी अंतर्भाव नहीं होगा, उसको अलग ही रहना पड़ता है, ना इधर ना उधर। नाम कोऽर्थः? न तद्धर्म परिपालनं भवितुमर्हति, नापि च एतद्धर्म परिपालनं भवितुमर्हति। न तद्धर्म परिपालन श्रेणी तत्र उपकल्पिता भवति, एतद्धर्म परिपालन श्रेणी अपि न उपकल्पिता भवति, क्योंकि रेस चेंज हो जाता है।
उसके अनुकूल श्रेणी भी नहीं है, इसका अनुकूल श्रेणी भी नहीं है, तो वो आगे अपना परंपरा बढ़ाने में योग्य उत्तम वैल्यू बेस्ड परंपरा प्रवर्धन में योग्य नहीं होंगे। दोनों गलत नहीं है, परंतु गलत सांकरी में हो गए, दोनों मिलने से हो गया। इसलिए अपने का आगे का संतान को योग्य मार्ग दिखाने के लिए हमें इस धर्म का परिपालन करना है, ये रेस का परिरक्षण करना है। अतः सांकर्यम दोषाय, सांकर्यम पापम नरके नियतम वासः भवति इति अनुशुश्रुमा इति श्री कृष्ण वदति। इसमें ज़्यादा प्रश्न नहीं पूछो, इस विषय में हमने तो बहुत पहले से बड़ों से सुना है, जो सुना है उसको अनुवर्तन करके जाओ। ज़्यादा प्रश्न करेंगे तो तर्क वितर्क कुतर्क हो जाएगा, उसमें विश्वास चला जाएगा। भवतीत्यनुशुश्रुमा ऐसा बोलते हैं, कितना स्पष्ट वाणी। व्यक्तेरभेदस्तुल्यत्वं संकरः जातिबाधकः एवञ्च अनवस्थितिः जातिबाधकः। अनवस्था घटे घटत्वं जातिः, घटत्वे घटत्वत्वं घटत्वत्वे घटत्वत्वत्वं घटत्वत्वत्वे घटत्वत्वत्वं जातिः न भवति। यत्र अनवस्था भवति तत्र जातिर्न, एक अवस्था भवेत्, स्थितिः एकत्र भवेत्। कुत्र घटत्वं जातिः, घटत्वत्वमेव जातिर्नास्ति। आप बोल सकते हैं, ग्रहण कर सकते हैं, परंतु वो जाति ही नहीं। धर्मः इति वक्तुं शक्यते। वो भी कितने तक, क्यों? क्योंकि बुद्धि घटत्व तक जाएगा और घटत्वत्व तक धर्म रूप में जाएगा, अथवा और किसी कोई को अत्यंत मेधावी प्रतिभावान है, उसका बुद्धि घटत्वं घटत्वत्वं घटत्वत्वत्वं तावत्पर्यन्तमपि गृहीतुं शक्नुयात् कदाचित्। ततोप्यग्रे बुद्धिरेव न गच्छति खलु। बुद्धिः एव बुद्धिर्गच्छति चेत् तर्हि तद् ज्ञातम् इति वक्तुं शक्यते। अन्यथा ज्ञानमेव न भवति चेत् सः कथं पदस्य अर्थः भवति। पदार्थः इति चेत् किं? पदस्य कश्चन अर्थः भवेत्। अर्थः स एव भवति यः बुद्धौ प्रतीतः भवति। बुद्धिप्रतीतेः विषय एव न भवति चेत् सः पदार्थः न। प्रतीति में शशशृंग विषय नहीं बनता है, इसलिए शशशृंगम पदार्थः नास्ति। शशः पदार्थः, शृंगम पदार्थः, पदेन सह अर्थः प्रतीतो भवति, परन्तु शशशृंगम न पदार्थः। कुतः? शशशृंगपदार्थे पदेन कोऽपि अर्थः प्रतीतो न भवति। एवं घटः पदार्थः, घटत्वं पदार्थः, घटत्वत्वं न पदार्थः। किमर्थमिति चेत् सः प्रतीतो न भवति। घटत्वत्वं पदार्थो भूत्वा प्रतीतो भवति चेदपि जातिः न। जातिरूपेण प्रतीतो न भवति, धर्मरूपेण प्रतीतो भवति। तर्हि घटत्वत्वमपि धर्मरूपेण प्रतीतो भवति वा इति चेत् येषां बुद्धिः तीक्ष्णा सुतीक्ष्णा च भवति, तेषां बुद्धिः तावत्पर्यन्तं गच्छति, ततोपि अग्रे तु न गच्छत्येव। इसलिए बोलते हैं पागल हो गए हम ऐसा। वहाँ तक क्यों? संख्या में ही नहीं जाता है। एकम दश शतम लक्षम कोटिः, दश कोटिः अर्ब, वहाँ से आगे नहीं जाते। ट्रिलियन बिलियन इतना ही बोल देते हैं। संस्कृत में तो शब्द है ही, ग्रहण भी बहुत कुछ मेधावी है तो उसको होगा, परंतु उसके आगे बुद्धि इसको भी नहीं चलता है। बुद्धि नहीं चलता है, इसलिए वहाँ से बिलियन ट्रिलियन बोल दिए। उसके बाद 10 बिलियन, 100 बिलियन, 1000 बिलियन नहीं, 10 ट्रिलियन, 100 ट्रिलियन, 1000 ट्रिलियन, 10,000 ट्रिलियन, लाख ट्रिलियन, करोड़ ट्रिलियन, इतना बोलना है।
वो भी बोल सकते हैं, परंतु बुद्धि वहां तक नहीं पहुंचता है। कहीं कहीं करोड़ का शब्द लेके उसका ट्रिलियन में जो होता है उसको परिवर्तन करके बोलेंगे तो थोड़ा कुछ 1 करोड़ करोड़ रुपये इतना बोल सकते हैं। 1 करोड़ करोड़ बोला तो ही बुद्धि थोड़ा हिल जाता है। 100 करोड़, 1000 करोड़, वहाँ 10,000 करोड़, 1 लाख करोड़, 10 लाख करोड़, 100 लाख करोड़, है ना। 100 लाख करोड़ माने क्या है? 1 करोड़ करोड़ ही होगा, वहाँ बुद्धि हिल जाता है। अतः अनवस्था किमर्थं दोषः इति चेत् बुद्धौ नाधिरोहति। अतः अनवस्था पदार्थरूपेणापि न भवति। अतः अनवस्थापि जातेः बाधकः। अतः संकरोऽथ अनवस्थितिः अपि जातिबाधकः। अतः घटत्वत्वं न जातिः इत्यर्थः। एवम् अनवस्था न जातिः। रूपहानिः अपि जातिबाधकः भवति। रूपस्य हानिः, स्वरूपस्य हानिः, स्वस्य स्वरूपस्य हानिः, तदानीं जातिः न भवति। कुत्र एतत् अवगन्तव्यमिति चेत् द्रव्यं गुणः कर्म अनन्तरं सामान्यं। द्रव्यं गुणः कर्म तेषु त्रिषु अपि जातिरस्ति। सा एव सत्ता इत्युच्यते। द्रव्यत्वं जातिः, गुणत्वं जातिः, कर्मत्वं जातिः। एतेषु द्रव्यत्वं द्रव्यमात्रे अस्ति, गुणत्वं गुणमात्रे अस्ति, कर्मत्वं कर्ममात्रे अस्ति, परन्तु सत्ता एतेषु त्रिषु वर्तते। अतः पराजातिः इत्येवं रूपेण उच्यते। तर्हि सामान्यत्वं जातिर्न वा इति शङ्कायां सत्यां सामान्यत्वं जातिः न भवति। सामान्यत्वजातौ सामान्यत्वस्य जातित्वेन स्वीकारे तस्य स्वरूपस्यैव हानिः भवति। किं स्वरूपं सामान्यस्य? सामान्यं किं करोति? व्यावर्तकं सामान्यं। सामान्यं किं करोति? व्यावृत्तिं कृत्वा दर्शयति। अत्र पात्रत्वमस्ति, अत्र उपनेत्रत्वमस्ति। अत्र विद्यमानम् उपनेत्रत्वं पात्रात् एनं पृथक् कृत्य दर्शयति। अतएव खलु घटत्वं। घटत्वमेव वस्त्रे वर्तते चेत् घटं वस्त्रम् उभयमपि घटमित्येव ब्रूयात्, न ब्रवीति। घटं घटमित्येव ब्रवीति, वस्त्रं वस्त्रमित्येव ब्रवीति। किमर्थं? तत्र घटत्वं गृहीतम्, अत्र वस्त्रत्वं गृहीतं। सत्यं खलु? नाम अत्र विद्यमानं वस्त्रत्वम् इमं वस्त्रम् इदं वस्त्रं घटात् व्यावर्तयति। पटे घटे विद्यमानं घटत्वम् इमं घटं पटात् व्यावर्तयति। अतः जातिः घटत्वं वा पटत्वं वा किं करोति चेत् व्यावृत्तिं करोति। अतः व्यावर्तकः सः। यथा विशेषः व्यावर्तकः नित्यद्रव्ययोः, तथा सामान्यमपि व्यावर्तकः। इसलिए स्वीकारते हैं सामान्य को, है ना। अभी सामान्य को किससे व्यावृत्ति करना है? जरूरत ही नहीं। इसलिए सामान्ये सामान्यत्वं जातिहीना। कुतः? व्यावर्तकत्वस्य तस्य स्वरूपमेव हतं भवति। क्या बोलेंगे हम? सामान्य में रहने वाला सामान्यत्वं किं करोति? अन्यस्मात् व्यावर्तयति इति वक्तव्यम्। तो अन्यस्मात् व्यावर्तयति इति चेत् तदानीं सामान्यं न व्यावर्तयति वा? तर्हि सामान्यं सामान्यत्वम् उभयोः को भेदः?
बैरी एव नास्ति, सोऽपि व्यावर्तकः एषोऽपि व्यावर्तकः। तदानीं किमभूत्, सामान्यत्वस्य यत् सामान्यस्य यत् स्वरूपमस्ति व्यावर्तकत्वं, तद्व्यावर्तकत्वं सामान्यत्वे आगतम् इति स्यात्। अतः स्वस्य स्वरूपमस्ति खलु, किं स्वरूपं, व्यावर्तकत्वरूपस्वरूपं, तदेव हतं भवति, नष्टं भवति, हानिर्भवति तत्कृते। अतः सामान्यत्वं न जातिः, स्वस्य स्वरूपस्य हानिः यस्य भवति सः जातिरूपेण उत्कीर्तितः न भवति। अतः सामान्यत्वं न जातिः। अतः रूपहानिः अपि जातेः बाधकः। समझ में आया? सामान्यत्व नित्य भी हो सकता है, अनेक समवेत भी हो सकता, बोल सकते हैं, परंतु उसमें व्यावर्तकत्व नहीं होने के नाते, व्यावर्तकत्व बोलेंगे तो सामान्य का जो व्यावर्तकत्व स्वरूप है उसके लिए बाधक आएगा, बाधा आएगा, क्योंकि उनका व्यावर्तकत्व उसका धर्म में चला गया ना। अतः स्वरूप हानिर्भवति इति कृत्वा सा जातिः न भवति इति एषः अपि जातिबाधकः। अनन्तरं रूपहानिः असम्बन्धः, रूपहानिरसम्बन्धो जातिबाधकसङ्ग्रहः। पश्यतु, प्रतियोगिता अनुयोगिता अन्यतर संबंधेन समवायाभावः, समवायाभावयोर्जातिमत्वे बाधकम्। असंबंधः अपि जातित्वे बाधकम्। संबंध अभावः तदेव असंबंधः। अभी आप बोल रहे हैं कि पृथ्वीत्वं जलत्वं द्रव्यत्वं गुणत्वं कर्मत्वं जातिः, सामान्यत्वं जातिर्नास्ति, कुतः स्वरूपहानिर्भवति। अस्तु, समवायत्वं जातिः इति स्वीकरोतु, एवञ्च विशेषत्वं जातिः इति भवतु। भवति खलु बुद्धिः, जिज्ञासा, अथवा अभावत्वं जातिः इति भवतु। यत् तेषां जातित्वेन रूपेण स्वीकारे संबंधस्य प्रश्नो भवति, सम्बन्धः न भवति। जातिः एकस्मिन् अस्ति इति चेत्, एकः पदार्थः अस्ति इति चेत् तदानीं केन सम्बन्धेन वर्तते इति प्रश्नो भवति। जातिव्यक्त्योः कः सम्बन्धः? जातिः एवञ्च व्यक्तिः, अनयोः सम्बन्धः कः? समवायः सम्बन्धः। द्रव्ये द्रव्यत्वं समवायेन अस्ति, गुणे गुणत्वं समवायेन वर्तते, घटे घटत्वं समवायेन वर्तते। इदानीं समवाये समवायत्वं वर्तते चेत् केन सम्बन्धेन इति वक्तव्यम्, इति प्रष्टव्यं, वक्तव्यं। तदानीं किम् उच्यते? समवायः इति उच्यते। न भवितुमर्हति। समवायः एव सम्बन्धः, तस्मिन् पुनः समवायसम्बन्धेन समवायत्वं वर्तते इत्येवं रूपेण भवति। तेन सम्बन्धेन स्वस्यैव तस्मिन् वृत्तिः इत्येतत्तु न भवितुमर्हति। देखिए, संयोगः सम्बन्धः, सः गुणः, गुणरूपः सः संयोगरूपः सम्बन्धः केन सम्बन्धेन भवति? समवायेन भवति। इदानीं समवायः अत्र अस्ति इति चेत् तदानीं समवायः केन सम्बन्धेन वर्तते इति वक्तव्यं भवति। तत्र पुनः समवायः नास्ति। एवं समवाय समवायत्वम् अङ्गीक्रियते चेत् तत्रापि पुनः समवायत्वं केन सम्बन्धेन वर्तते इति वक्तव्यं। तत्पुनः समवायः इति वक्तव्यो भवति। अतः सम्बन्धः एव न सिद्ध्यति इति कृत्वा असम्बन्धः एव तत्र जातेः बाधकः। अत्र असम्बन्धो नास्ति। द्रव्ये द्रव्यत्वं
अङ्गीक्रियते तत् समवायसम्बन्धेन भवति, अतः सम्बन्धो अस्ति तत्र, अत्र तु सम्बन्धः एव नास्ति, अतः असम्बन्धः एव बाधकः। एवम् अभावे अभावत्वं धर्मः भवति, परन्तु जातिः न भवति। कुतः चेत् अभावे अभावत्वं केन सम्बन्धेन वर्तते इति वक्तव्यं, तत् पुनः समवायः इति वक्तव्यो भवति, अभावे समवायः न भवति। अतः सम्बन्धाभावः एव असम्बन्धः एव तत्र जातित्वे बाधकं। कस्य जातित्वे? अभावत्वस्य जातित्वे बाधकम्। अतः अभावत्वं जातिः न, समवायत्वं जातिः न। अतः सामान्यं न भवति समवायत्वं, सामान्यं न भवति अभावत्वं। कुतः? असम्बन्धरूप जातिबाधकस्य तत्र सत्त्वात्। पश्यन्तु, नित्यः एकः अनेकसमवेतः एवञ्च एतादृशजातिबाधकरहितः यो वर्तते स एव जातिः इत्येवं रूपेण व्यवहारयोग्यो भवति, अन्यः जातिः न। अतः एतादृश षड्जातिबाधकरहितः एव सामान्यं भवति, रहितमेव सामान्यं भवति। रूपहानिरसम्बन्धो जातिबाधकसङ्ग्रहः इति। पूर्वमेव उक्तमासीत्, एषा जातिः परा जातिः अपरा जातिः इत्येवं रूपेण द्विविधा भवति। परा जातिः का? द्रव्यगुणकर्मवृत्तिः या जातिः वर्तते, सत्ता जातिः, सा परा जातिः, अधिकदेशवृत्तिः जातिः। परभिन्ना च या जातिः सैवा अपरतयोच्यते, द्रव्यत्वादिकजातिस्तु परापरतयोच्यते। तत्पूर्वमुक्तमासीत्, द्रव्यत्वादिकवृत्तिस्तु सत्तापरतयोच्यते इति पूर्वमासीत्। अत्र द्रव्यत्वादिकजातिस्तु परापरतयोच्यते। द्रव्यत्वजातिः परा जातिः, द्रव्यादित्रिकवृत्तिस्तु सत्ता, सा परा जातिः। द्रव्यत्वजातिः परा जातिरपि भवति, अपरा जातिरपि भवति। घटत्वादिजातिः अपरा जातिः, घटमात्रवृत्तिः जातिः इत्यर्थः। तर्हि परत्वम् अपरत्वं नाम किं? तद्भक्ति। परत्वम् अधिकदेशवृत्तित्वम्, अपरत्वम् अल्पदेशवृत्तित्वं। तर्हि सत्ता परतयोच्यते इत्युक्तं खलु। पूर्णरूपेण परा एव सा, तत्र अपरत्वं नास्ति सत्तायाः। किमर्थमिति चेत् तदपेक्षया अन्या परा जातिः नास्ति, नाम अधिकदेशवृत्तिः नास्ति। एषा एका एव जातिः, त्रिषु विद्यमाना जातिः सत्ता जातिः। अतः तद्दर्शयति, सकलजात्यपेक्षया सत्तायाः अधिकदेशवृत्तित्वात्। सकलजातिः चेत् द्रव्यत्वं, घटत्वं, गुणत्वं, जलत्वम् इत्यादि सर्वजात्यपेक्षयापि सत्ताजातेः अधिकदेशवृत्तित्वात् तस्य परत्वं। तदपेक्षया नाम सत्तापेक्षया अन्याः सर्वाः अपि जातयः अपराः जातयः, नाम अल्पदेशवृत्तयः जातयः इत्यर्थः। तदपेक्षया च अन्यासां जातीनाम् अपरत्वं। तर्हि पृथिवीत्वं किं भवति? सत्ता अपरापि भवति, अपरापि भवति। कथं? पृथिवीत्वाद्यपेक्षया द्रव्यत्वस्य पृथिवी द्रव्यत्वादिकं द्रव्यत्वजातिः परापि जातिः भवति, अपरापि जातिः भवति। कथं? तद्दर्शयति। पृथिवीत्वापेक्षया द्रव्यत्वस्य परत्वात् अधिकदेशवृत्तित्वात् परा जातिः। कथं? द्रव्यत्वस्य अधिकदेशवृत्तित्वात्। द्रव्यत्वं कुत्र अस्ति?
पृथिव्यां जले तेजसी इति नवद्रव्येषु वर्तते। अतः सा परा जातिः। जातित्वं अधिकदेशवृत्तित्वात् व्यापकत्वं परत्वं, व्यापकत्वात् परत्वं, सत्तापेक्षया अल्पदेशवृत्तित्वात् नाम व्याप्यत्वात् अपरत्वं। नाम कोऽर्थः? अत्र अपरः अपि शब्दः आगतः। व्याप्यः व्यापकः इति। व्यापकः परः, व्याप्यः अल्पः, व्यापकः अधिकदेशवृत्तिः जातिः, अधिकदेशवृत्तिः इत्यर्थः। व्याप्यः नाम अल्पदेशवृत्तिः इत्यर्थः इति। अतः अधिकदेशवृत्तिः व्यापकः सत्ताजातिः, अल्पदेशवृत्तिः व्याप्यः द्रव्यत्वजातिः, सा अपरा इत्यर्थः इति। अतः अपरत्वं सत्तापेक्षया अल्पदेशवृत्तित्वात् अपरत्वं नाम व्याप्यत्वं। एवञ्च पृथिवीत्याद्वाद्यपेक्षया अधिकदेशवृत्तित्वात् द्रव्यत्वस्य परत्वं नाम व्यापकत्वम्। अतः द्रव्यत्वं परमपि भवति अपरमपि भवति। नाम व्यापकः अपि भवति व्याप्यः अपि भवति। नाम अधिकदेशवृत्तिः अपि भवति अल्पदेशवृत्तिः अपि भवति। सत्तापेक्षया अल्पदेशवृत्तिः, पृथिवीत्वापेक्षया अधिकदेशवृत्तिः है ना। अतः द्रव्यत्वं सत्तापेक्षया व्याप्यः, पृथिवीत्वापेक्षया व्यापकः। अतः द्रव्यत्वं सत्तापेक्षया अपरा जातिः, एवञ्च पृथिवीत्वापेक्षया परा जातिः, अधिकदेशवृत्तिः जातिः। द्रव्यत्वं खलु परा जातिः इति। परत्वम् अपरत्वम् उभयमपि भवति इत्यर्थः। तत्कथं? व्यापकत्वात् परापि स्यात्, व्याप्यत्वात् अपरापि च। द्रव्यत्वं पृथिवीत्वापेक्षया व्यापकत्वात् परा भवति, एवञ्च सत्तापेक्षया व्याप्यत्वात् अपरापि भवति। तदेव उक्तमत्र। व्याप्यत्वात् व्यापकत्वात् परापि स्यात्, व्याप्यत्वात् अपरापि च सा जातिः भवति। का जातिः? द्रव्यत्वजातिः भवति। अतः द्रव्यत्वं परम् अपरञ्च इत्यर्थः इति। अग्रे विशेषस्य निरूपणम्। अन्त्यो नित्यद्रव्यवृत्तिः विशेषः परिकीर्तितः। तत्कथमिति अग्रे आलोकयामः। एकवारं न्यायबोधिन्यां विद्यमानम् एतावत्पर्यन्तभागमालोक्य विशेषस्य भागो यो वर्तते तदपि अधीत्य आगन्तव्यम्। तदानीम् एतस्मिन् बोधे तावान् क्लेशः न भवति। अस्तु। चूडामणीकृतविधुर्वलयीकृतवासुकिः भवो भवतु भव्याय लीलाताण्डवपण्डितः। अस्मद्गुरुपरम्परायै नमो नमः।